नमस्काराः बन्धवः। सिद्धान्तकौमुद्याः भवादिप्रकरणपाठे भवतां सर्वेषां स्वागतम् अस्ति। अद्य त्रयोदशाधिकद्विशततमः पाठः प्रारभ्यते। विगते पाठे रञ्जरागे इति धातुपर्यन्तं केषाञ्चित् धातूनां रूपाणि निगदितानि। ततः अग्रे शप आक्रोशे इत्यारभ्य केषाञ्चित् धातूनां रूपाणि इदानीम् उच्यन्ते। शप धातुः वर्तते आक्रोशे अर्थे। आक्रोशः कः भवति? आक्रोश शब्देन कीदृशः अर्थः विवक्षितः इति व्याक्रियते ग्रन्थकारेण। आक्रोशो विरुद्धानुध्यानम्, विरुद्धम् अनिष्टं यत् अनुध्यायति वदति। केनचित् जनेन रुष्टेन अन्यस्मै पुरुषाय जनाय यद् किमपि अनिष्टं विरुद्धं कथयति तव एतादृशं भवतु, एवम् अनिष्टं तव भवतु इति सः उच्यते शापः। भाषायां श्रापः इत्युच्यते। श्राप इति वस्तुतः शाप शब्दः अस्ति। शप धातोः घञ् शाप शब्दः सिद्ध्यति। स्वरिते तो वर्तते उभयपदी, किंच धातुरयम् अनिट् वर्तते पकारान्तेषु अनिट् कारिकासु अस्य पाठो वर्तते। मन्यहन् नाप आप क्षिप क्षुपि तप तिपस् तृप्यति दृप्यति लिप लुप वप शप स्वप सृपि। तदनुसारं रूपाणि वक्तव्यानि। लिडादिषु सार्वधातुकेषु लकारेषु तु शपि प्रत्यययोगे कार्याणि भवन्ति, सिद्ध्यन्ति रूपाणि। परस्मैपदे लटि लकारे शपति शपतः शपन्ति शपसि शपथः शपथः शपामि शपावः शपामः। आत्मनेपदे शपते शपेते शपन्ते शपशे शपेथे शपद्वे शपे शपावहे शपामहे। लिटि लकारे धातुर्द्वित्वे अभ्यासे हलादिशेषे नलि परे उपधाया अकारस्य वृद्धौ शशाप इति रूपम्। अतुषादिषु हेत्वाभ्यास लोपो भवतः। अतः एक हल मध्ये नादेशादेर लिटि इति सूत्रेण। थाली भारद्वाज नियमेन इडागम विकल्पे इडागम पक्षे थलि च सेटि इति हेत्वाभ्यास लोपो भवतः। इडागमाभावे हेत्वाभ्यास लोपो न भवतः। अतः लिटि परस्मैपदे रूपाणि भवन्ति। शशाप शेपतु शेपुः शेपिथ शशप्थ शेपथुः शेप शशाप शशप शेपिव शेपिम। आत्मनेपदे शेपे शेपाते शेपिरे शेपिषे शेपाते शेपिद्वे शेपे शेपिवहे शेपिमहे। लुटि अनिट्कत्वात् शप्ता शप्तारौ शप्तारः शप्तासि शप्तास्थः शप्तास्थ शप्तास्मि शप्तास्वः शप्तास्मः। आत्मनेपदे शप्ता शप्तारौ शप्तारः शप्तासे शप्तासाते शप्ताद्वे शप्ताहे शप्तास्महे शप्तास्महे। लिटि परस्मैपदे शप्स्यति शप्स्यतः शप्स्यन्ति शप्स्यसि शप्स्यतः शप्स्यता शप्स्यामि शप्स्यावः शप्स्यामः। आत्मनेपदे
शप्स्यते शप्स्येते शप्स्यन्ते शप्स्यसे शप्स्येते शप्स्यद्वे शप्स्ये शप्स्यावहे शप्स्यामहे। लोटी परस्मैपदे शपतु शपतात् शपतां शपन्तु शप शपतात् शपतं शपत शपानि शपाव शपाम। आत्मनेपदे शपतां शपेतां शपन्तां शपस्व शपेतां शपध्वं शपै शपावै शपामहे। लङि परस्मैपदे अशपत अशपतां अशपन् अशपः अशपतं अशपत अशपम् अशपाव अशपाम। आत्मनेपदे अशपत अशपेतां अशपन्त अशपथाः अशपेथां अशपध्वम् अशपे अशपावहि अशपामहि। विधिलिंगी परस्मैपदे शपेत शपेतां शपेयुः शपेः शपेतं शपेत शपेयं शपेव शपेम। आत्मनेपदे शपेत शपेयातां शपेरन् शपेथाः शपेयातां शपेध्वं शपेय शपेवहि शपेमहि। आशीर्लिंगी परस्मैपदे शप्यात् शप्यास्तां शप्यासुः शप्याः शप्यास्तं शप्यास्त शप्यासं शप्यास्व शप्यास्म। आत्मनेपदे शप्सिष्ट शप्सीयास्तां शप्सीरन् शप्सिष्ठाः शप्सीयास्तां शप्सीध्वं शप्सीय शप्सीवहि शप्सीमहि। लुङि लकारे परस्मैपदे हलन्तलक्षणायां वृद्धौ अशाप्सीत् अशाप्ताम् अशाप्सुः अशाप्सीः अशाप्तम् अशाप्त अशाप्सम् अशाप्स्व अशाप्स्म। आत्मनेपदे अशप्त अशप्साताम् अशप्सत अशप्थाः अशप्साताम् अशब्ध्वम् अशप्सि अशप्स्वहि अशप्स्महि। लृङि परस्मैपदे अशप्स्यत् अशप्स्यताम् अशप्स्यन् अशप्स्यः अशप्स्यतम् अशप्स्यत अशप्स्यम् अशप्स्याव अशप्स्याम। आत्मनेपदे अशप्स्यत अशप्स्येताम् अशप्स्यन्त अशप्स्यथाः अशप्स्येताम् अशप्स्यध्वम् अशप्स्ये अशप्स्यावहि अशप्स्यामहि। एवं सर्वाणि रूपाणि निगदितानि। अत्र कानिचन रूपाणि लिखितानि शशाप शेपे उभयोः पदयोः लिटि लकारे एकैकं रूपं शप्ता इति अनिट्कत्वं दर्शयितुं लुटि लकारे एकं रूपम् अशाप्सीत् लुङि लकारे परस्मैपदे अशप्त आत्मनेपदे हि एकैकं रूपं भवतु। अग्रे धातुरस्ति त्विष दीप्तौ दीप्तौ अर्थे कान्तौ अर्थे त्विष धातुः वर्तते षकारान्तः। लघुपधा वर्तते उपधायाः इकारस्य शपि गुणो भविष्यति। अस्य धातोः लटि लकारे परस्मैपदे रूपाणि त्वेषति त्वेषतः त्वेषन्ति त्वेषसि त्वेषथः त्वेषथ त्वेषामि त्वेषावः त्वेषामः। आत्मनेपदे त्वेषते त्वेषेते त्वेषन्ते त्वेषसे त्वेषेते त्वेषद्वे त्वेषे त्वेषावहे त्वेषामहे। लिटि परस्मैपदे तित्त्वेष तित्त्विषतुः तित्त्विषुः तित्त्वेषिथ तित्त्विषथुः तित्त्विष तित्त्वेष तित्त्विषिव तित्त्विषिमान्। धातुः अनिट् वर्तते। कृषिः त्विष तुष द्विष दुष पुष्य पिष विष शिष शुष श्लिष्यतयः। अग्रे घसिः वर्तते। तत्र आगतः अयं धातुः। उक्तेषु धातुषु त्विष धातुः वर्तते। अनिट् अस्ति
परंतु लिटि लकारे थलि अपि भारद्वाज नियमः न प्रवर्तते। कुतः? यतो हि धातुरयम् अजन्तोऽपि नास्ति अकारवान् अपि नास्ति, तेन क्रादिनियमेन नित्यमेव इडागमो भवति। परस्मैपदे अपि आत्मनेपदे अपि। परस्मैपदे रूपाणि उक्तानि, इदानीम् आत्मनेपदे रूपाणि वक्तव्यानि। आत्मनेपदे भवन्ति तित्विषे, तित्विषाते, तित्विषीरे, तित्विशिषे, तित्विषाते, तित्विष्विद्वे, तित्विषे, तित्विषिवहे, तित्विषिमहे। अग्रे लुटि लकारे धातो अनिट्कत्वात् त्वेष्टा, त्वेष्टारौ, त्वेष्टारः, त्वेष्टासि, त्वेष्टास्थः, त्वेष्टास्थ, त्वेष्टास्मि, त्वेष्टास्वः, त्वेष्टास्मः। आत्मनेपदे त्वेष्टा, त्वेष्टारौ, त्वेष्टारः, त्वेष्टासे, त्वेष्टासाते, त्वेष्टाद्वे, त्वेष्टाहे, त्वेष्टास्वहे, त्वेष्टास्महे। लिटि लकारे स्यो प्रत्यये परे धातोः शकारस्य षढोः कः सि इति ककारः। ककारात् परस्य स्यो प्रत्ययावयव सकारस्य मूर्धन्यादेशः। कषयोः योगे क्ष इति रूपं। तेन रूपाणि भवन्ति परस्मैपदे त्वेक्ष्यति, त्वेक्ष्यतः, त्वेक्ष्यन्ति, त्वेक्ष्यसि, त्वेक्ष्यथः, त्वेक्ष्यथ, त्वेक्ष्यामि, त्वेक्ष्यावः, त्वेक्ष्यामः। आत्मनेपदे त्वेक्ष्यते, त्वेक्ष्येते, त्वेक्ष्यन्ते, त्वेक्ष्यसे, त्वेक्ष्येते, त्वेक्ष्यद्वे, त्वेक्ष्ये, त्वेक्ष्यावहे, त्वेक्ष्यामहे। लोटि परस्मैपदे त्वेषतु, त्वेषता, त्वेषतां, त्वेषन्तु, त्वेष, त्वेषता, त्वेषतं, त्वेषत, त्वेषाणि, त्वेषाव, त्वेषाम। आत्मनेपदे त्वेषतां, त्वेषेतां, त्वेषन्तां, त्वेषस्व, त्वेषेतां, त्वेषद्वं, त्वेषै, त्वेषावहै, त्वेषामहै। लङि परस्मैपदे अत्वेषत्, अत्वेषताम्, अत्वेषन्, अत्वेषः, अत्वेषतम्, अत्वेषता, अत्वेषम्, अत्वेषाव, अत्वेषाम। आत्मनेपदे अत्वेषत, अत्वेषेताम्, अत्वेषन्त, अत्वेषथा, अत्वेषेथाम्, अत्वेषद्वम्, अत्वेषे, अत्वेषावहि, अत्वेषामहि। विधिलिङ्गि परस्मैपदे त्वेषेत्, त्वेषेतां, त्वेषेयुः, त्वेषेः, त्वेषेतं, त्वेषेत, त्वेषेयं, त्वेषेव, त्वेषेम। आत्मनेपदे त्वेषेत, त्वेषेयातां, त्वेषेरन्, त्वेषेथाः, त्वेषेयाथां, त्वेषेध्वं, त्वेषेय, त्वेषेवहि, त्वेषेमहि। आशीर्लिङ्गि परस्मैपदे त्विष्यात्, त्विष्यास्तां, त्विष्यासुः, त्विष्याः, त्विष्यास्तं, त्विष्यास्त, त्विष्यासं, त्विष्यास्व, त्विष्यास्म। आत्मनेपदे त्विक्षिष्ट, त्विक्षीयास्तां, त्विक्षीरन्, त्विक्षिष्ठा, त्विक्षीयास्थां, त्विक्षीध्वं, त्विक्षीय, त्विक्षीवहि, त्विक्षीमहि। आशीर्लिङ्गि रूपाणि उक्तानि। इदानीं लुङि लकारे अयं त्विष् धातुः शलन्तः वर्तते, इगुपधः वर्तते, अनिट् च वर्तते। अतः चलेः सिजादेशं बाधित्वा शल इगुपधादनिटः क्सः इति सूत्रेण चलेः स्थाने क्सादेशो भवति। तत्र स इति सकाराकार विशिष्टम् अकारान्तं रूपं भवति। त्विष धातोः मूर्धन्य शकारस्य षढोः कहसि इति सकारे परे कत्वं, ककारात् परस्य स प्रत्ययावयव सकारस्य षत्वं, कषयोः योगे क्ष इति रूपं। क्सस्य कित्वात् त्विष धातोः उपधायाः गुणो न भवति, किंपि च इति निषेधात्। तेन परस्मैपदे रूपाणि भवन्ति
अत्वीक्षत अत्वीक्षताम अत्वीक्षन् अत्वीक्षः अत्वीक्षतम अत्वीक्षत अत्वीक्षम अत्वीक्षाव अत्वीक्षाम। आत्मनेपदे अत्वीक्षत अत्वीक्षाताम अत्वीक्षन्त अत्वीक्षथा अत्वीक्षाथाम अत्वीक्षध्वम अत्वीक्षि अत्वीक्षावहि अत्वीक्षामहि। आतामी परे आत्मामी परे इति च परे सस्याचि इति सूत्रेण सप्रत्ययावयवस्य अकारस्य लोपो भवति। अतः आतामी आथामी परे आतामः आथामः आकारस्य आतो ङितः इति आदेशो न भवति। अतः परस्य ङितः आकारस्य आदेशो भवति। तत्र अकारलोपे सति अतः परत्वाभावात् आदेशो न भवति। अतः अकारलोपे सम्मेलने रूपं भवति अत्वीक्षाताम अत्वीक्षाथाम एवमेव इति परे अत्वीक्षि। अग्रे लृङि लकारे परस्मैपदे अत्वीक्ष्यत अत्वीक्ष्यताम अत्वीक्ष्यन् अत्वीक्ष्यः अत्वीक्ष्यतम अत्वीक्ष्यत अत्वीक्ष्यम अत्वीक्ष्याव अत्वीक्ष्याम। आत्मनेपदे अत्वीक्ष्यत अत्वीक्ष्येताम अत्वीक्ष्यन्त अत्वीक्षथा अत्वीक्ष्येथाम अत्वीक्ष्यध्वम अत्वीक्ष्ये अत्वीक्ष्यावहि अत्वीक्ष्यामहि। एवं अस्य धातोः सर्वाणि रूपाणि निगदितानि। अत्र कानिचन रूपाणि लिखितानि। त्वेषति त्वेषते उभयोः पदयोः लटि लकारे, तित्वेष तित्विषे उभयोः पदयोः लिटि लकारे, त्वेष्टा लिटि लकारे, त्वेक्ष्यति त्वेक्ष्यते उभयोः पदयोः लिटि लकारे, त्विष्यात् त्विक्षिष्ट उभयोः पदयोः आशीर्लिङि, अत्वीक्षत अत्वीक्षताम अत्वीक्षन् लुङि लकारे प्रथम पुरुषे त्रिषु वचनेषु अत्वीक्षत अत्वीक्षाताम अत्वीक्षन्त अत्वीक्षताः अत्वीक्षथाः एतानि चत्वारि रूपाणि आत्मनेपदे प्रथम पुरुषे त्रिषु वचनेषु मध्यम पुरुषैकवचने च। तत्र अत्वीक्षाताम इति द्विवचने कसस्याचि इति अकारलोपं दर्शयितुं स्मारयितुम् इदं रूपम् उक्तम् भवतु। अग्रे यज धातुः वर्तते अतितरां प्रसिद्धः यजमानः अस्मादेव धातोः जायते। यज धातोः लटि लटः स्थाने शानजादेशे आत्मनेपदे परस्मैपदे शत्री भवति आत्मनेपदे शानच भवति। परस्मैपदे यजन आत्मनेपदे यजमानः। यः आत्मार्थं यजते सः यजमानः, यः परार्थं यजते सः यजन्। यजनं यागः यज्ञः इज्या इष्टिः एतानि सर्वाणि रूपाणि सर्वे प्रयोगाः अस्यैव धातोः सन्ति। यज्ञः इत्यत्र यज् धातोः नङ् प्रत्ययः वर्तते। यज् याच यत रक्ष विच्छ प्रक्षो नङ् इति सूत्रेण नङ् प्रत्ययान्ताः पुल्लिङ्गाः सन्ति याच्या शब्दं विहाय। याच्या इति स्त्रीलिङ्गं लोकात्। याच्यां मोघा वरमधिगुणे नाधमे लब्धकामा। यज्ञः इत्यत्र नङ् प्रत्ययः अस्ति। यजनम् इत्यत्र ल्युट् प्रत्ययः अस्ति। इष्टिः इत्यत्र क्तिन् प्रत्ययः अस्ति। यागः इत्यत्र घञ् प्रत्ययः अस्ति। एवं रूपाणि भवन्ति। प्रयोगाः अपि सर्वत्र येषां दृश्यन्ते। पुत्रेष्टि शब्दे इष्टि शब्दः वर्तते। यज धातोः रूपाणि
वक्तव्यानि लटी लकारे परस्मैपदे यजति यजतः यजन्ति यजसि यजथः यजथ यजामि यजावः यजामः आत्मनेपदे यजते यजेते यजन्ते यजसे यजेथे यजध्वे यजे यजावहे यजामहे। लिटि लकारे यज धातो लिटि लिटः स्थाने प्रथम पुरुषैक वचने परस्मैपदे तिपि तिपः स्थाने णलि यज अ धातुर्द्वित्वे यज यज अ अभ्यासे हलादि शेषे यज अ यज अ अस्याम अवस्थायाम अभ्यासे यह यकारः तस्य संप्रसारण विधानार्थं सूत्रम उपस्थाप्यते। किमस्ति सूत्रम? लिट्यभ्यासस्योभयेषाम्। अत्र सूत्रे कानि पदानि सन्ति? लिटि अभ्यासस्य उभयेषां त्रीणि। लिटि इति सप्तम्येकवचनम्, अभ्यासस्य इति षष्ठ्येकवचनम्, उभयेषाम् इति षष्ठी बहुवचनम्। किं भवति अनेन सूत्रेण? संप्रसारणं। संप्रसारणम् इति पदम् अनुवर्तते। कुतः? श्यङः संप्रसारणं पुत्रपत्योस्तत्पुरुषे इति सूत्रात् संप्रसारणम् इति पदम् अनुवृत्तं भवति। तेन अर्थः कः जायते? उभयेषाम् अर्थात् वच्यादीनां ग्रह्यादीनां च। उभयेषाम् इत्यस्य अयम् अर्थः कथं जायते? वच्यादीनां ग्रह्यादीनां च। यतः अस्मात् सूत्रात् पूर्वम् एतत् सूत्रद्वयं वर्तते, वचि स्वपि यजादीनां किति। ततः परम् अस्ति ग्रहिज्या वै व्यधि वष्टि विचति वृश्चति पृच्छति भृज्यतीनां ङिति च। अत्र उभयेषाम् इति पदेन पूर्वोक्तयोः ग्रहणं वर्तते। कयोः? वच्यादेः ग्रह्यादेश्च। अतः उभयेषाम् इत्यस्य अर्थो जातः वच्यादीनां। के सन्ति वच्यादयः? वचि स्वपि यजादयः। यजादयः के सन्ति? यजादयः सन्ति नव। अस्मात् यज धातोः परे अत्र भ्वादि प्रकरणे यावन्तः धातवः सन्ति ते सर्वे यजादयः सन्ति। तेषां नवानां परिगणनं क्रियते। यजिर्वपिर्वहिश्चैव वसिर् वेय व्येय इत्यपि वेयवदि श्वयतिश्चैव यजाद्याः स्युरिमे नव। नव यजाद्याः सन्ति। बचिः दशमः, स्वपिः एकादशः। एवं एकादश धातवः अत्र सूत्रे निर्दिष्टाः सन्ति। अग्रे ग्रहिज्या इत्यादि सूत्रे नव धातवः सन्ति। ग्रहिज्या वै व्यधि वष्टि विचति वृश्चति पृच्छति भृज्यति। नव धातवः सन्ति। आहत्य विंशतिः धातवः जाताः। तो एतेषां सर्वेषां विंशतिसङ्ख्यायां विद्यमानानां धातूनां किं भवति? अभ्यासस्य संप्रसारणं स्यात्। अभ्यासस्य संप्रसारणं भवति। कुत्र भवति? लिटि लकारे। अत्र वर्तते लिटि लकारः, तत्र वर्तते अभ्यासः। कः? य इति शब्दः। तत्र भवति संप्रसारणम् अनेन सूत्रेण। संप्रसारणं किं भवति? यणः स्थाने इक्। यणः संप्रसारणम् इति सूत्रेण संप्रसारणसंज्ञा विधीयते। य इत्यत्र अभ्यासे यण् कः वर्तते? यकारः। तस्य स्थाने इक् आदेशः कः भविष्यति? इकारः। स्थानसाम्यात् इचु यशानां तालु। यकारः अपि तालव्यः, इकारः अपि तालव्यः। यकारस्य स्थाने इक् भवति इकारः। अग्रे वर्तते अकारः। इकारात् संप्रसारणात् परः यः अकारः तस्य संप्रसारणाच्च इति सूत्रेण पूर्वरूपं भवति। पूर्वरूपे कृते अभ्यासे इ इति रूपं जातम्। अग्रे वर्तते यज अ णलि परे उपधायाः अकारस्य वृद्धिः आकारः। तर्हि किं रूपं शुद्धं?
इयाज। अग्रे अतुषादिषु कित्सु प्रत्ययेषु द्वित्वात् प्राक् द्वित्वं बाधित्वा प्रथमं संप्रसारणं भविष्यति। केन सूत्रेण? द्वित्वं बाधित्वा संप्रसारणार्थं सूत्रं वर्तते वचि स्वपि यजादीनां किति। वचि स्वप्योः बचेः बच धातोः स्वपेः स्वप धातोः यजादीनां च ये यजादयः नव उक्ताः इदानीमेव एतेषां सर्वेषां धातूनां संप्रसारणं स्यात्। संप्रसारणादेशो भवति कुत्र? लिटि। लिटि नहीं किति। लिटि तु पूर्वस्मिन् सूत्रे वर्तते। किति कित् प्रत्ययः यत्र कुत्रापि भवतु तिङ्क्षु वा कृत्सु वा तेषु कृत्सु सर्वेषु प्रत्ययेषु परतः वच्यादीनां वचि स्वपि यजादीनां संप्रसारणं भवति। यज धातोः लिटि लकारे प्रथम पुरुष द्विवचने तसि प्रत्यये तस्ये स्थाने अतुषादेशे यज अतुष इत्यत्र अतुषः कित्वं भवति असंयोगाल् लिट् कित्। द्विवचने ये प्रत्ययाः बहुवचने च ये प्रत्ययाः ते सर्वे कितो भवन्ति। तो कित् प्रत्ययः अस्ति अतुष् तस्मिन् परतः यज इत्यस्य वचि स्वपि यजादीनां किति इत्यनेन संप्रसारणं प्राप्तं। किंच अतुष् वर्तते लिट् अतः तस्मिन् परे लिटि धातोरनभ्यासस्य इति धातोर्द्वित्वमपि प्राप्तं। तत्र किं कार्यं स्यात्? द्वित्वं प्रथमं स्यात् अथवा संप्रसारणं प्रथमं स्यात्। तत्र द्रष्टव्यं यत् अनयोः सूत्रयोः परः कः अस्ति? लिटि धातोरनभ्यासस्य इति पूर्वः अस्ति, परः अस्ति वचि स्वपि यजादीनां किति। तस्मात् अनेन सूत्रेण परत्वात् द्वित्वं बाधित्वा पूर्वं संप्रसारणं भवति। संप्रसारणं किं भवति? यजि इत्यत्र यः यण् यकारः तस्य स्थाने इकारादेशो भवति। संप्रसारणाच्च इति पूर्वरूपे किं रूपं जायते? इज्। इदानीं पुनः प्रसंगविज्ञानात् सिद्धम् इति परिभाषया यद्यपि विप्रतिषेधशास्त्रेण द्वित्वं बाधितम् अस्ति तथापि बाधितस्यापि संप्रसारणानन्तरं तस्य द्वित्वस्य पुनः प्रवृत्तिर्भवति। यज् इज् इत्यस्य द्वित्वे कृते इज् इज् अतुष् अभ्यासे हलादिशेषे इ इज् अतुष् सवर्ण दीर्घे इज् अतुष् सम्मेलने इज् अतुष् ऋत्वे विसर्गे इज् अतुः इति रूपम्। एवं द्विवचने बहुवचने च त्रिषु पुरुषेषु पूर्वं संप्रसारणं ततः द्वित्वम् अभ्यासलोपे सवर्ण दीर्घे रूपाणि भवन्ति। एकवचनेषु एकवचन प्रत्ययाः कितः न भवन्ति अतः तत्र वचि स्वपि यजादीनां किति इति सूत्रं न प्रवर्तते। तत्र तु द्वित्वे कृते अभ्यासे संप्रसारणं भवति। केन? लिट्यभ्यासस्योभयेषाम् इत्यनेन। किंच अयं यज धातुः अनिट् वर्तते। अनिट्त्वात् थलि इड् विकल्पो भवति भारद्वाज नियमेन। इडागम पक्षे इयजिथ इति रूपम्। इया इडागमा भावे इयजथ इत्यत्र जकारस्य भ्रश्च इति सूत्रेण षकारादेशे तद्योगेन ठकारस्य ष्टुत्वेन ठकारे रूपद्वयं भवति। तेन लिटि रूपाणि एवं प्रकारेण भवन्ति। इयाज ईजतुः ईजुः इयजिथ इयष्ठ ईजथुः ईज इयाज इयज ईजिव ईजिम। आत्मनेपदे तु सर्वेपि प्रत्ययाः कितः एव सन्ति अतः सर्वत्र संप्रसारणे कृते ततः द्वित्वे रूपाणि भवन्ति। ईजे ईजाते ईजिरे ईजिषे ईजाथे ईजिद्वे ईजे ईजिवहे ईजिमहे। अत्रैव पाठविरामो विधेयः। ओम शांति शांति शांति।